या देवतायाः श्रीकार्तिकेयस्य भूमौ एकः संकल्पः कृतः आसीत्। वस्तुतया स्वामिपादानाम् एव निर्देशेन अथवा अनुग्रहेण अत्र संस्कृतभारत्याः कार्यं वयं जानीमः। संभाषणमाध्यमेन संस्कृतभाषायाः समाजे सर्वत्र व्याप्तिः, तद्वारा भाषायाः तथैव राष्ट्रस्य अस्माकं संस्कृतेः च सेवा करणीया इति। तत्र प्रथमं तु व्यवहारः एव आगच्छति। व्यवहारे कथं संस्कृतभाषां पुनरपि आनेतुं शक्नुमः इति 1980तमवर्षतः संस्कृतभारती यत्नं कुर्वती अस्ति। अग्रिमं सोपानमस्ति शास्त्राध्ययनं। यथा आरम्भसमये एव अस्माकं मार्गदर्शकाः ज्येष्ठाः वदन्ति स्म, सम्भाषणतः शास्त्रपर्यन्तम् अस्माकं कार्यम् इति। तथा सम्भाषणकार्येषु सम्भाषणशिबिरं, ततः अग्रे गमनाय पत्राचारशिक्षणयोजना, तथा गीताशिक्षणकेन्द्रं तस्य एकः पाठ्यक्रमः। एवं भाषायाः विविधमुखानां परिचयार्थम् अध्ययनार्थं केचन मार्गाः संस्कृतभारत्या आरब्धाः एव आसन्। क्रमेण शास्त्रदृष्ट्या गन्तव्यं। तत्र तत्र व्याकरणवर्गाः, न्यायवर्गाः इत्यादयः आयोजिताः एव भवन्ति स्म। क्रमेण शास्त्र अध्ययनार्थम् एकं केन्द्रम् आवश्यकम् इति चिन्तनं, काश्याम् एकं केन्द्रम् इति विचारः अस्ति। तस्य कार्याणि अधुना आरब्धानि सन्ति। तथा अत्र केरलेषु अपि एतादृशमेकं केन्द्रं भवतु इति विचारेण शारदा गुरुकुलम् इति कार्यम् आरब्धम्। अत्र बालानां शिक्षणं, शास्त्रपरिचयः, क्रमेण ये सम्भाषणमाध्यमेन भाषा लोकं प्रविष्टवन्तः तेषां शास्त्रपरिचयः, अग्रे अधिकं शास्त्राध्ययनं कर्तुम् अपि समर्थाः भवेयुः। तदर्थं मार्गदर्शनं करणीयम् इति विचारः। तथा स्वामिपादाः यदा अत्र पूर्वं समागताः आसन्, अत्र कार्यस्य आरम्भः एव जातः आसीत्। तदानीमेव एतादृशः विचारः आसीत्। ततः आरभ्य योगशास्त्रशिबिरतः आरभ्य प्रतिवर्षं तेषाम् अत्र उपस्थितिः भवति स्म। तथैव एकैकशास्त्रग्रन्थस्य अध्ययनं प्रचलति स्म। प्रथमं पातञ्जलयोगसूत्राणि, अनन्तरं साङ्ख्यशास्त्रं, मीमांसाशास्त्रं, वैशेषिकशास्त्रम्, इदानीं न्यायसूत्राणाम् अपि अध्ययनं चलति। एतत् सर्वं किमर्थं करणीयम् इति सामान्यविचारः तु अस्माकम् अस्ति एव। विस्तरेण मध्ये मध्ये स्वामिनाम् अपि मार्गदर्शनं वयं प्राप्तवन्तः। अग्रे किं किं करणीयमस्ति, अस्माकं कर्तव्यं कियदस्ति इति चिन्तयामः चेत् तस्य सीमा एव नास्ति इति वक्तुं शक्यते एव। कारणम् एतानि शास्त्राणि यानि प्राचीनानि इति वदामः, प्राचीनमिति एकया दृष्ट्या वक्तुम् अयोग्यमस्ति। तानि सर्वाणि अपि चिरपुरातनानि सन्ति, नित्यनूतनानि सन्ति। परन्तु कालदृष्ट्या पश्यामः चेत् किञ्चित् पूर्वतनकाले आविष्कृतानि शास्त्राणि अद्यतनपरिप्रेक्ष्ये तेषाम् आविष्कारः करणीयः अस्ति। तया दृष्ट्या एव किञ्चित् कार्यं वयं कुर्वन्तः स्मः। तत्र सर्वेषां सहयोगः अपेक्षितः एव अस्ति। केन्द्रीयसंस्कृतविश्वविद्यालयः वयं जानीमः, दिल्ली केन्द्रमस्ति। भारते सामान्यतया सर्वेषु प्रान्तेषु सामान्यतया तेषां केन्द्राणि सन्ति। सद्यः वर्षद्वयात् पूर्वं केन्द्रीयसंस्कृतविश्वविद्यालयः इति स्थानमपि तेभ्यः प्राप्तं। तस्य गुरुवायूर् परिसरस्य
निदेशकाः डॉक्टर के शैन् महोदयाः अद्य अध्यक्षरूपेण अत्र उपस्थिताः सन्ति। वसुधया तेषां तथा ICPR भारतीय दार्शनिकानुसन्धान परिषत् इति दिल्ल्यां यत् दर्शनशास्त्राणाम् अध्ययनं प्रचारः इत्यादिकं कर्तुं केन्द्रसर्वकारद्वारा स्थापितं संस्थानं तेषाम् आर्थिकसहयोगः अपि अस्याः कार्यशालायाः कृते अस्ति। अतः केन्द्रसंस्कृतविश्वविद्यालयस्य निदेशकानां शैन् महोदयानाम् अहं स्वागतं करोमि। महोदयः शिक्षाविद् अस्ति, कविः अस्ति, तथा सामाजिककार्यकर्ता अपि अस्ति। संस्कृतभारती तथा अन्य शैक्षिकसंस्थासु अपि महोदयानां सहकारिता अथवा कार्यम् अस्ति एव। तथा स्वामिनां परिचयस्य आवश्यकता तु नास्ति, अतः अहम् अग्रे गतवान्, क्षम्यताम्। किन्तु केवलम् औपचारिकदृष्ट्या केवलं वदामः एव। तेषां नामस्मरणं तु पुण्याय एव अस्ति। हरिब्रह्मेन्द्रानन्दस्वामितीर्थपादाः अत्र उत्तरकाश्यां विद्यमान आदिशङ्करब्रह्मविद्यापीठस्य मुख्य आचार्याः तथा अत्यन्तं तपोनिष्ठाः अत्यन्तं ज्ञानदायिनः इत्येव वक्तव्यं। सर्वत्र तेषाम् अध्ययनं केवलं न, ज्ञानं दातुं ते अत्यन्तं कुशलाः। तथा केवलं नास्ति, तेषां कारुण्यं वर्तते। तद् अत्र पूर्वतनवर्गेषु अपि अस्मिन् वर्गेपि विद्यमानाः ये सहभागिनः सन्ति ते सर्वे जानन्ति एव। कारुण्यं नास्ति चेत् तथा विषयं स्वीकर्तुम् अपि वयं न शक्नुमः। तत् तलं भिन्नम् अस्ति। शिक्षणं केवलं न, तत्र कारुण्यस्य प्रवाहः, तेन ज्ञानं तु उदेति एव। तथा वयं तादृश अनुग्रहं प्राप्तवन्तः। स्वामिपादानां चरणकमलयोः साष्टाङ्गप्रणामपूर्वकम् अत्र स्वागतं वदामि। तथैव अहम् उक्तवान्, अस्माकं कार्यं यथा प्राचीनशास्त्राणि सन्ति, प्राचीन इति पदप्रयोगः स्वाभाविकः इति कारणेन वदामि, परन्तु तेषां शास्त्राणाम् अद्यतनकाले का प्रसक्तिः अस्ति। यदा स्वामिपादानां कथनेषु अपि वयं किञ्चित् श्रुतवन्तः, परन्तु बहूनि कार्याणि करणीयानि सन्ति, तानि प्रकाशम् आनेतव्यानि सन्ति। तादृशं न्यायशास्त्रं धर्मशास्त्रम् एतत् सर्वं मिलित्वा अस्माकम् इदानीन्तन विधिशास्त्रं नियमव्यवस्था अस्ति एव। अधिकाः अंशाः अद्यापि नियमकार्येषु यत् प्रचलति पाश्चात्यम् अथवा ब्रिटिश् कालस्य एव अवशिष्टानि बहूनि सन्ति। परन्तु एतस्य देशस्य एक दर्शनमस्ति, केवलं शास्त्रं न। तस्य आधारेण नियमानां पुनः रचना अपि करणीया अस्ति। तया दृष्ट्या केन्द्रसर्वकारस्य प्रयत्नः बहुधा आरब्धः एव अस्ति। तस्मिन्नेव मार्गे अड्वोकेट् श्रीकला भगिनी कार्यम् अपि कर्तुं निश्चितवती अस्ति। यथा श्रीकला भगिनी अत्र कोच्चि मध्ये यत् उच्चन्यायालयः वर्तते तत्र कार्यं करोति। लक्षद्वीप इत्यस्य तत्र निरीक्षणार्थं तत्रत्य कार्याणां सञ्चालनार्थं केन्द्रसर्वकारस्य एका समिति स्टाण्डिङ्ग् कौन्सिल्, तत्र सीनियर् स्टाण्डिङ्ग् कौन्सिल् इति दायित्वमपि भगिन्याः वर्तते। भगिनी इति एतत् कारणेन अपि वदामि, एषा संस्कृतं पठितवती स्नातकस्तरे, तदनन्तरं संस्कृतभारत्याः पूर्णकालिककार्यकर्तृरूपेण कार्यं कृतवती। गृहं तु कोच्चि मध्ये अस्ति, कोळिकोड् जनपदे कार्यं कृतवती। तदनन्तरं LLB स्वीकृतवती, अनन्तरम् अधिवक्तृरूपेण कार्यं करोति। अतः सा अद्य अतिथिरूपेण आगता अस्ति। अपरम् एकं कार्यमपि तस्याः नाम्ना सह योजनीयम् अस्ति एव। एकम् अधुना सा चिन्मय विश्वविद्यालये LLM अपि कृतवती। तत्र धर्मशास्त्रविषयस्य
उपयोगः अथवा धर्मशास्त्रम् इदानीन्तन विधिशास्त्रं तयोः तोलनं कृत्वा अध्ययनं कृतवती। तथैव सामाजिककार्येषु यथा ज्ञानं भवतु, पदानि भवन्ति, तत्सर्वं भवन्ति, आयन्ति, गच्छन्ति, परन्तु चिरम् अस्ति एकं सामाजिककार्यं, सेवा, तद् मुख्यमस्ति। अतः राष्ट्रसेविका समिति इति भगिनीनाम् एका संस्था अस्ति। केचन जानन्ति, केचन कदाचित् न जानीयुः। राष्ट्रीय स्वयं सेवक संघम् RSS इति एकम् अस्ति। तत्र अधिकं पुरुषाणां तत्र कार्यम् अस्ति, तेषां नेतृत्वे तत् कार्यं चलति। संघः राष्ट्रीय स्वयं सेवक संघम्, तादृशमेव कार्यं महिलाः नेतृत्वं कृत्वा करोति राष्ट्रसेविका समिति इति। तस्याः समित्याः केरळराज्यस्य, केरळप्रान्तस्य कार्यवाहिका इत्युक्ते सेक्रेटरी, कार्यदर्शिनी इति रूपेणापि कार्यं करोति। तथा अत्र एर्णाकुलं जनपदे आलुवा इति एकं स्थानमस्ति। तत्र एक महिलानां स्वाश्रयत्वं वर्धयितुम् एकं केन्द्रमस्ति। बहूनि अन्यानि कार्याणि तदनुबन्धरूपेण चलन्ति। तस्याः संस्थायाः एकः न्यासः अस्ति, तस्य न्यासस्य अध्यक्षा अपि अस्ति। एवं विद्यमान श्रीकला भगिनीमपि कार्यक्रमाय स्वागतीकरोमि। तथा कार्यक्रमस्य अन्ये अत्र केचन अतिथयः इत्युक्ते न्यासस्यापि जनाः सन्ति। अनिल कुमार महोदयः अस्ति, शारदा गुलुगुरं यद् नागार्जुन न्यासः अस्ति तस्य कोषाध्यक्षः अस्ति, महोदयः आगतवान् अस्ति। शशिमहोदयः अपि नागार्जुन न्यासस्य न्यासी अस्ति। अन्ये अपि अत्र केचन प्रमुखाः आगताः सन्ति, एर्णाकुलतः आगताः सन्ति, अत्र समीपतः अपि अन्ये आगताः सन्ति। तथा वयं सर्वे परिचिताः, अस्माकं परिचिताः एव तर्कसङ्ग्रहस्य अध्ययनसमये कथं महोदयस्य पुनः परिचयस्य आवश्यकता एव नास्ति, तादृशः संयोजकः एतस्याः कार्यशालायाः डॉक्टर श्रीधर राजमहोदयः अत्र अस्ति एव। महोदयः एतस्य सञ्चालनं कथं कृतवान् इति वक्तव्यं नास्ति एव, वयं जानीमः। पदे पदे यत् यत् आवश्यकम् अत्रैव स्थित्वा, तदपि न महोदयस्य एकं कष्टमपि अस्ति, तदपि स्मरणीयम् इति भासते। किञ्चित् अनारोग्यकारणेन पथ्यमस्ति। पथ्यमिति यद् भोजनम् अत्र क्रियते तद् खादितुं न शक्यते। तर्हि किं करणीयं? स्वयं पाकः करणीयः। स्वयं पाकं कृत्वा भोजनं करोति स्म। दिनद्वयम् अत्र कृतं, परन्तु तद् पथ्यस्य कृते पूर्णम् आनुकूल्यं न भवति स्म। अतः पुनः गृहे तदेव करोति स्म, तदेव अत्रापि अनुवर्तितवान्। तथापि अत्रैव स्थित्वा सर्वेषु कार्येषु सम्यक् रूपेण समायोजनं कृत्वा सम्यक् कृतवान्। तस्मै अपि गुरुकुलपक्षतः स्वागतं वक्तव्यं नास्ति, गुरुकुलस्य एव भागः अस्ति, तथापि औपचारिकरूपेण वदामि। सर्वेषाम् एकवारं पुनः स्वागतम् उक्त्वा विरमामि। निश्चयेन ईश्वरस्य अनुग्रहः अस्ति एव, अन्यथा कार्याणि एवं न चलन्ति। श्रेयांसि बहु विघ्नाः सन्ति एव, परन्तु विघ्नेषु सत्सु अपि अग्रे गन्तुं तां प्रेरणां ददाति भगवान्। तस्यैव अवतारम् अथवा तस्यैव सान्निध्यं सुब्रह्मण्यस्य सान्निध्यं। तथैव आवश्यकमस्ति महापुरुषाणां सङ्घः मार्गदर्शनं। वयं तु प्रेरणां प्राप्तवन्तः परन्तु केन मार्गेण गच्छामः कदाचित् शङ्का तु भवत्येव। तथा स्वामिपादानां तादृशानां ज्येष्ठानां तपस्विनां मार्गदर्शनं पदे पदे अस्ति। पुनः कार्यकर्तॄणां सर्वेषां निरन्तरं प्रयत्नः तदपि अस्ति। एतत् त्रयं मिलित्वा एतत् कार्यम् अग्रे गच्छति। तस्मिन् कार्ये अग्रेपि अस्माकं सर्वेषामपि पूर्णसहयोगः भवत्येव इति विश्वासेन सर्वेषां पुनरेकवारं नमस्कारं कृत्वा विरमामि। वदामः संस्कृतं जयतु भारतम्। धन्यवादः नन्दकुमार्जी। नन्दकुमार महोदयः संस्कृतभारत्याः अखिलभारतीयमन्त्री इति उत्तरदायित्वं स्वीकृत्य कार्यं कुर्वन् अस्ति।
महोदयस्य परिवारः संस्कृतपरिवारः अस्ति। आजीवनं संस्कृतकार्यमेव करोमि इति धिया संस्कृतस्य कृते कार्यं कुर्वन् अस्ति। तथा अत्र शारदा गुरुकुलस्य न्यासस्य अध्यक्षः अपि अस्ति श्रीमान् नन्दकुमार महोदयः। महोदयं अस्मिन् कार्यक्रमे स्वागतं करिष्यामि। अत्र अस्माकं मध्ये श्रीमान् शैन् महोदयः अध्यक्षरूपेण उपस्थितः अस्ति। साहित्य आचार्यः वर्तन्ते। एवं NCTE सौत् रीजियन् मध्ये अध्यक्षपदम् अलङ्कृतवान् पूर्वं। संस्कृत अनुरागी तथा संस्कृतकार्यकर्ता अपि अस्ति। सम्प्रति केन्द्रीयसंस्कृतविश्वविद्यालयस्य गुरुवायूर् परिसरस्य निदेशकः अस्ति। अध्यक्षभाषणं करोतु इति महोदयं प्रार्थये। श्रीकान्ताय कल्याणनिधिं श्री वेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीगुरुभ्यो नमः। अधिमञ्चं विराजमानाः अत्यन्त आदरणीयाः सर्वशास्त्रपारावारपारङ्गताः स्वामी चरणाः श्रीकलामहाभागाः, मम ज्येष्ठभ्राता नन्दकुमार महोदयाः, अत्र समवेताः विभिन्नप्रान्तेभ्यः समागताः संस्कृतछात्राः, भाग्यवन्तः, सर्वेषां नमस्कारः। अत्यन्त आमोदस्य विषयः अस्माकं भारतस्य विभिन्नराज्येभ्यः पुनः बेङ्ग्लादेशतः अपि समागताः छात्राः अस्माकं भगवतः सुब्रह्मण्यस्य आस्थाने अत्र पुण्यक्षेत्रे समागताः इति। वयं संस्कृतं सम्भाषणेन आरम्भं कुर्मः, परन्तु सम्भाषणं केवलं प्रथमसोपानमेव भवति इति वयं सर्वे जानीमः। शास्त्राध्ययनम् अपेक्षते। अद्यतनसमये विश्वविद्यालयेषु संस्कृतं भवति, शास्त्राध्ययनं न्यूनं भवति। पुनः संस्कृत अध्ययनं कुर्वत्सु छात्रेषु कतिचन एव शास्त्रनिष्ठाः भवन्ति। एवं समस्याः जायन्ते। तस्मिन् समये एतादृश गुरुकुलं, शारदा गुरुकुलसदृश गुरुकुलं वर्तते, यत्र ये कार्यक्रमाः जायन्ते अवश्यं तस्य परिणामः अत्युत्तमाः भवन्ति इति पूर्वकाल अनुभवः अस्माकम्। इदानीं भवन्तः सर्वेपि अत्यन्तभाग्यवन्तः। मम तु भवताम् उपरि असूया भवति, यतः कार्यबाहुल्यात् अहम् एकदिनमपि अत्र आगत्य उपविष्टुं न पारयामि। कदाचित् मनसि भवति सर्वं त्यजामि इति। श्रीचरणानां सान्निध्ये उपविश्य न्यायशास्त्रं पठितुं भाग्यम् इत्युक्ते एतत् महत् सौभाग्यं भवति। शास्त्रनिष्ठा अस्माकं जीवने आगच्छति इत्युक्ते तद् पूर्वजन्मनः पुण्यं भवति, सर्वेषां तु न भवत्येव। इदानीं नन्दकुमार महोदयेन यथा उक्तम्, इदानीम् अस्माकं कालः अग्रे गच्छति। संस्कृतं भवति, संस्कृतशास्त्राणां प्राधान्यं पूर्वकाले यद् आसीत्, इदानीं तस्य प्राधान्यस्य परिवर्तनं जायते। यतः शास्त्राणाम् आधुनिक विज्ञानेन सह समायोज्य अग्रे सारणीयं भवति। तदर्थं प्रयत्नः अपेक्षते। अतः अस्माकं दृष्टेः परिवर्तनम् अपेक्षते। इदानीम् अस्माकं नूतन शिक्षा सम्प्रदायः आगतः वर्तते, न्यू एजुकेशन् पॉलिसी। तत्र भारतीयज्ञानपरम्परायाः प्राधान्यविषये उक्तमस्ति। तस्य आधुनिकज्ञानपरम्परया सह योजनस्य प्राधान्यमपि उक्तं वर्तते।
अतः इदानीन्तनसमये अस्माभिः तादृशचिन्तनमपि करणीयं यत् अस्माकं शास्त्रे विद्यमानं ज्ञानं वर्तते तस्य आधुनिककाले कथं प्रयोजनं भवति इति अनुसन्धानस्य अपेक्षा वर्तते। पुनः यावत् वयम् आधुनिककाले अस्माकं शास्त्रस्य प्रयोजनं न दर्शयामः तावत् जनाः नाङ्गीकुर्वन्ति। अतः तादृशकार्यम् अस्माभिः इतः परं करणीयं भवति। न केवलं तत् अस्माकं अस्पृष्टाः बहवः विषयाः विज्ञानविषयाः वैज्ञानिकविषयाः बहवः सन्ति। तेषामपि बहिरानेन अपेक्षते, पुनः अग्रे सारणमपि अपेक्षते। इदानीं मासत्रयात् पूर्वम् अस्माकं विश्वविद्यालयस्य अस्माकं गुरुवायूर् परिसरे भारतीयगणितस्य उपरि एकः 7 दिनात्मकः कार्यक्रमः चालितः। इदानीं नन्दकुमार महोदयः वदन्ति इतः परम् अस्माकं यत् भौतिकशास्त्रं वर्तते, फिजिक्स् केमिस्ट्रि इत्यादि विषयेषु अपि अत्र कार्यक्रमाः भविष्यन्ति। अस्माकम् अहं चिन्तयामि यद् अस्माकं विश्वविद्यालयस्य सौभाग्यमस्ति यत् शारदा गुरुकुलेन सह संयुक्तरूपेण एतादृशकार्यक्रमाः चाल्यन्ते इति तत्र अस्माकं विश्वविद्यालयस्य सौभाग्यं भवति। यतः अत्र यत् कार्यं चलति तत्र निष्ठा भवति। निष्ठा अस्ति इति कृत्वा परिणामोऽपि उत्तमः भवति। अस्माकं विश्वविद्यालयेषु, न केवलं अस्माकं विश्वविद्यालये, सर्वत्रापि कार्यक्रमाः चाल्यन्ते। तत्र कार्यक्रमस्य चालनार्थं कार्यक्रमः चाल्यते तावदेव। चालितं रिपोर्ट् निर्मितं समर्पितं तावदेव। प्रयोजनं किमस्ति इति कोऽपि न चिन्तयति। अत्र प्रयोजनं विचिन्त्य एव अस्माभिः कार्यं क्रियते। अतः तत्र अतएव अहं चिन्तयामि विश्वविद्यालयरूपेण वयं यदि चिन्तयामः चेत् कदाचित् सम्पूर्णभारतात् छात्राः न आगमिष्यन्ति। अत्र छात्राः आगच्छन्ति इत्युक्ते अस्य महत्त्वम् अस्ति इति। ये अत्र न्यायशास्त्रस्य आधारभूततत्त्वानि पठितुं समागताः ते भाग्यवन्तः भवन्तः। वयं जानीमः काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् इति आप्तवाक्यं वर्तते। अतः यत्किमपि शास्त्रं वयं पठितुम् इच्छामः अस्माकम् इच्छा कस्मिन्नपि शास्त्रे भवितुमर्हति। परन्तु न्यायशास्त्रं वा व्याकरणशास्त्रं विना वयम् अग्रे गन्तुं न पारयामः। तथा अस्ति न्यायशास्त्रस्य आवश्यकता सर्वेषु अपि शास्त्रेषु वर्तते। अतः भवन्तः न्यायशास्त्रं सम्यक् पठन्ति चेत् अग्रे सर्वाणि अपि शास्त्राणि पठितुं शक्नुवन्ति, तथैव व्याकरणमपि। अतः भवन्तः इदानीं केवलं सम्भाषणे एव न तिष्ठन्ति, अग्रे प्रविष्टाः इति अत्यन्त आनन्दस्य आमोदस्य विषयः भवति। इतः परमपि शास्त्राणि पठन्तु। शास्त्राणि अस्माकं भारतस्य आत्मा भवति। तस्य संरक्षणम् अस्माकं सर्वेषां कर्तव्यमस्ति। केवलम् आधुनिक उपरितलस्पर्शिरूपेण वयं संस्कृतं तदस्ति एतदस्ति इति संस्कृतविषये वदामः चेत् तस्य प्रयोजनं नास्ति एव। संस्कृते प्रविशामः, संस्कृते प्रविश्य शास्त्रं पठामः, अनन्तरं तस्य प्रचारं कुर्मः। अधीतिबोध आचरणप्रचारः इति तस्य अनुवर्तनं वयं कुर्मः। अहम् अधिकं न वदामि। मौनं भूषणम् अपण्डितानाम् इति चाणक्यवचनमस्ति। अतः श्रीचरणानां पुरतः किमपि न वदामि शास्त्रविषये। अहं शास्त्रम् अधिकं न जानामि। दौर्भाग्यात् अहं शास्त्रं पठितवान्, परन्तु दौर्भाग्यात् अहं शिक्षाशास्त्रे प्रविष्टवान्। अतः शिक्षाशास्त्रे एव मम तदपि एकः सागरं भवति। अतः तत्रैव मम लग्नता आसीत्। अस्तु, पुनः अहम् एकवारं भवतां सर्वेषामपि अभिनन्दनं करोमि। भवन्तः अग्रे संस्कृतं शास्त्राणि पठन्तु। पश्यन्तु तत्र परिवर्तनं कथमस्ति इति पश्यन्तु। तत्र प्रायः 60-70 वयस्काः अत्र उपविशन्ति शास्त्राणि पठितुम्। एतत् अस्माकं महत् सौभाग्यमस्ति अस्माकं भारतीयानाम्। अस्तु, भवतां सर्वेषामपि कृतज्ञतां निवेद्य अहं विरमामि। जयतु भारतं, जयतु संस्कृतं। धन्यवादः। धन्यवादः श्री शैन् महोदयः। अत्र अस्माकं मध्ये उपविष्टवती अस्ति श्रीकला भगिनी।
भगिन्याः परिचयं नन्दकुमार महोदयेन कृतं। मुख्यप्रभाषणं करोतु इति भगिनीं प्रार्थयामि। वेदिकायाम् उपविष्टवद्भ्यः श्रीमद्भ्यः स्वामी पादेभ्यः मम नमस्कारः। अनन्तरं वेदिकायाम् उपविष्टवद्भ्यः श्रैन् महोदयभ्यः तथा नन्दज्येष्ठेभ्यः सर्वे न्यायशास्त्र पठितारेभ्यः मम कथने कदाचित् दोषः भवेत्, तथापि संस्कृतेन एव वक्तुं प्रयत्नं करोमि। सर्वेषामपि मम नमस्कारः। वस्तुतया अत्र अप्रतीक्षित प्रातःकाले दूरवाणीं कृत्वा उक्तवती आगच्छामि दर्शनं कर्तुम् इच्छामि तथा, परन्तु तदानीं तावत्पर्यन्तम् अहं न जानामि स्म मम नाम एवं लिखितमस्ति इति। पुनः अपि अत्र आगत्य मम मनसि अस्तु भवतु, विशिष्ट अतिथि खलु, प्रथमतया वदामि अहम् अत्र अतिथि नास्मि, तदापि मम सन्तोषः भवति। यदा अतिथि आगच्छति तत्र तावत् एव कार्यं भवति खलु, अधिकं कार्यं कर्तव्यं न भवति खलु इति। परन्तु इदानीमेव मम मुख्यभाषणमिति तत् दायित्वमपि मम शिरसि पतितं। वस्तुतः तदर्थम् अहं सिद्धा नास्मि। गतवर्षेभ्यः अपि अहम् एतस्य वर्गस्य ज्ञानं मम आसीत्। नन्दज्येष्ठः मम कृते प्रेषितवान् अपि आसीत्। तस्मिन्नेव समये मम मनसि आसीत् न्यायशास्त्रं पठनीयं। किमर्थम् इत्युक्ते अहं BA पर्यन्तं संस्कृतं पठितवती, जनरल् विषयरूपेण एव पठितवती। तदानीं न्यायम् इत्युक्ते केवलं यत्र यत्र धूमः तत्र तत्र अग्निः, तावदेव एकं वाक्यम् इदानीमपि स्मरामि, तावदेव आसीत्। वयं जानीमः एकं लघु पुस्तकमस्ति, BA पठनविषये पुस्तकानि मध्ये एतदेव लघुपुस्तकं, पठितुमपि सुखकरं, कण्ठस्थीकरणं कर्तुमपि सुखकरम् अस्ति। परन्तु पुनः अग्रे अग्रे गच्छामः चेत् तस्य पुस्तकस्य विशकलनं कियत् कर्तव्यं, नो चेत् तत् पारावारम् अस्ति इति वक्तुम्, एकं वयं वदामः एकं कडल् इति, तत्र द्रष्टुं न शक्नुमः अन्तिमं कुत्र अस्ति इति। तादृशम् एकं पुस्तकमस्ति, तादृशम् एकं संस्कृते विज्ञानकोशः अस्ति इति। तत्र एकं श्रमः करणीयः मम मनसि आसीत्। पुनः एव मम कर्मस्थानम् एवं अधिवक्तृरूपेण आरब्धं। तदानीमपि मम मनसि एतस्य योजनं कथम् इति न आसीत्। BA पर्यन्तं संस्कृतमेव पठितवती, संस्कृत एका एव भाषा सम्यक् जानामि स्म। आङ्ग्लेयभाषायां किञ्चिदपि ज्ञानं, कथम् आङ्ग्लेयभाषायाः उपयोगः करणीयम् इति अपि सम्यक् न जानामि स्म। वयं केरळे अन्ये स्थानेषु अहं न जानामि, संस्कृतविद्यालयेषु ये पठन्ति यत् किमपि न लभते अन्यत् कोर्स्, तादृशाः संस्कृतं गच्छन्ति इति अपि अस्ति। अध्यापकः अपि इदानीं किञ्चित् भेदः आगतः इति चिन्तयामि। परन्तु तत्र किमर्थम् एतत् पठनीयम् इति अध्यापकः तेपि जानीतवन्तः वा न जानामि। तस्य सम्बन्धः नीतिशास्त्रस्य नो चेत् न्यायशास्त्रेण सह अन्यत् इदानीन्तन काले कः सम्बन्धः इति उक्त्वा न पाठितवन्तः। अतः केवलं परीक्षार्थं पठितवन्तः। इदानीमपि वयं न्यायशास्त्रं पठतु, नो चेत् न्यायम् इत्युक्ते तत् केवलं नियमम् इति अन्ये ये न्यायशास्त्रं न पठितवन्तः ते चिन्तयन्ति। परन्तु वयं जानीमः न्यायशास्त्रं तु पदार्थज्ञानमेव, सत्यं खलु? न जानामि, अहमपि तथा। परन्तु तत्र न्यायशास्त्रे स्वीकृतं तत्त्वानि
पदार्थज्ञानं कथम् अपग्रथनं करोति. पदार्थज्ञानम् इत्युक्ते तत्र वस्तुतः लोके किम् अस्ति, पृथ्व्यां तेजो वायु आकाशकाल दिक्कात्मा मनांसि, तद् BA समये पठितवती. इदानीं तत् एव केवलं मनसि अस्ति. इत्युक्ते अत्र किम् अस्ति तस्य स्थापनम्, एतदेव इति स्थापनं करोति. सः मार्गः एव न्यायशास्त्रे लीगल् नियमरङ्गे जुडिशियल् मध्ये अपि करोति. नियमानि बहूनि सन्ति, परन्तु विशेषतया क्रिमिनल् नियमे एविडेन्स् आक्ट् मध्ये न्यायशास्त्रस्य उपयोगः एव अस्ति वस्तुतया. परन्तु वयं वदामः एविडेन्स् आक्ट् पूर्वं नन्दज्येष्ठः सूचितवान् आसीत्, न्यायशास्त्रम् इदानीं पाश्चात्यशास्त्रात् स्वीकृतं तत्त्वानि इति. परन्तु यथा अहम् एकं लघु उदाहरणम् अधिकं वक्तुम् एतावद्भ्यः पण्डितजनेभ्यः समक्षं वक्तुम् अहं सक्षमा नास्मि. तथापि एकम् उदाहरणम् इत्युक्ते अहमपि न्यायशास्त्रं सम्यक् न पठितवती इति कारणेन अहं तत्र सोदाहरणं वक्तुं न शक्नोमि. आगामि वर्गे एतादृशं वर्गे सम्पूर्णं भागं कृत्वा किञ्चित् न्यायं पठित्वा आगामि वर्गे एतादृशं मुख्यभाषणं कर्तुम् अहं प्रयत्नं करोमि. इदानीम् एकम् उदाहरणं. पूर्वम् अहं शशिमहोदयः तत्र अत्र नाम वेदाङ्कुश्या सह सम्भाषणं कुर्वन् आसीत्. तस्मिन् समये अहं गत्वा तयोः मध्ये किञ्चित् इण्टर्वेन्शन् कृत्वा लिखित्वा स्थापितवती. प्रमाणानि एविडेन्स् आक्ट् तत्र सेक्षन् आरम्भं करोति. तत्र सम्पूर्णम् एविडेन्स् आक्ट् मध्ये किम् अस्ति इत्युक्ते फैक्ट्स् एव. फैक्ट्स् इत्युक्ते वस्तुतः वयं वदामः खलु अत्र पदार्थमेव फैक्ट्स्. फैक्ट्स् एव तत्र स्पष्टीकरणं करोति. तदर्थं फैक्ट्स् तत्र स्पष्टीकरणं कर्तुं प्रमाणानि आवश्यकानि एव. तदेव तर्कशास्त्रेपि इति चिन्तयामि. दोषः भवेत् तत्रापि न्यायशास्त्रे तर्कशास्त्रे पदार्थज्ञानं तत्र सत्यं कदाचित् दोषः अस्य. तत्र प्रमाणानि 4 प्रत्यक्षम् अनुमानम् उपमानं शब्दः. एविडेन्स् आक्ट् मध्ये एतस्य फैक्ट्स् तत्र स्पष्टीकरणं नो चेत् तत्र एस्टाब्लिश् लीगल् वर्ड्स् मध्ये एस्टाब्लिश् वदति. प्रत्यक्षस्य डैरेक्ट् एविडेन्स् इति वदति. प्रत्यक्ष डैरेक्ट् एविडेन्स्, अनुमानम् इन्डैरेक्ट् एविडेन्स्. यत्र डैरेक्ट् एविडेन्स् नास्ति तत्र अनुमानं स्वीक्रियते. प्रत्यक्षम् अस्ति चेत् सेकेण्डरी एविडेन्स् तत्र न गच्छति, इन्डैरेक्ट् एविडेन्स् न गच्छति एव. प्रत्यक्षमेव बेस्ट् एविडेन्स् इति वदति. डैरेक्ट् एविडेन्स् एव बेस्ट् एविडेन्स् इति वदति. इत्युक्ते एकः कार्यः तत्र भवति, डैरेक्ट् विट्नेस् भवति, नो चेत् डॉक्युमेण्ट्स् भवति. तत्रापि एविडेन्स् द्वयमस्ति, विट्नेस् ओरल् एविडेन्स् एण्ड् डॉक्युमेण्टरी एविडेन्स्. ओरल् एविडेन्स् अपि एतादृशं प्रमाणं प्रत्यक्षम् अनुमानं द्वयमपि भवति. डॉक्युमेण्टरी एविडेन्स् तदपि प्रत्यक्षं भवति, अनुमानं भवति, द्वयमपि भवति. परन्तु यत्र प्रत्यक्षम् एविडेन्स् नास्ति, बहुषु केस् मध्येपि प्रत्यक्ष एविडेन्स् दुर्लभमेव भवति. सेकेण्डरी एविडेन्स् इन्डैरेक्ट् एविडेन्स् मध्ये गच्छति, सर्कम्स्टान्शियल् एविडेन्स् इति वदति. तत्र अनुमानमेव करोति, इन्फरेन्सस्, प्रिसम्प्शन्स् इति सर्वं वदति. वयं प्रिसम्प्शन्स् करोति. अतः एव भवन्तः पत्रिकायां पठन्ति एव एतस्य अक्विटल्
कोर्ट् अक्विटल् दत्तमस्ति. किमर्थम् इत्युक्ते इट् इस् नाट् प्रूव्ड् बियाण्ड् रीसनबल् डौट्स्. प्रूव्ड् बियाण्ड् रीसनबल् डौट्स् इति वदति. तत्र तु वयं अहम् उक्तवती प्रिसंप्शन्स् एव करोति, इन्डैरेक्ट् एण्ड् प्रत्यक्षं तु तत्र रीसनबिलिटि न आगच्छति. परन्तु सेकेण्डरी एविडेन्स् मध्ये आगच्छति चेत् तत्र बियाण्ड् रीसनबल् डौट्स् सेकेण्डरी एविडेन्स् आवश्यकम्. तत्र कथम् इत्युक्ते इन्डैरेक्ट् अनुमानं करोति. तत्र वयं जानीमः यत्र यत्र धूमः तत्र तत्र अग्निः, तथा एव करोति. इति तदर्थं डिजिटल् एविडेन्स् सर्वं तस्य फोन् लोकेशन् पश्यति. एकं कार्यम्, एकं मर्डर् सम्भवति इति चिन्तयतु. एक अक्यूस्ड् अस्ति, परन्तु एविडेन्स् नास्ति सः तत्रैव आसीत् इति. तस्य फोन् लोकेशन् पश्यति, अनन्तरं वदति सः तस्य फोन् लोकेशन् तत्रैव आसीत्. एवञ्च यत्र सः आसीत् तत्रैव एतत् कार्यम् अभवत् इति. तद् सेकेण्डरी एविडेन्स् मध्ये आगच्छति, अनुमानम् इति वदति. तदपि अङ्गीकृतमस्ति. अनन्तरं तृतीयं तु उपमानम् आगच्छति. उपमानं तु वीकर् एविडेन्स् एव. अहम् उक्तवती प्रत्यक्षं तु स्ट्राङ्ग् एव, अनुमानं द्वितीयं तदपि एक्सेप्टेबल् एव. परन्तु उपमानमपि अङ्गीकरोति यत्र तद् कोरोबरेटिव् एविडेन्स् इति आगच्छति. उपमानं सर्कम्स्टान्शियल् डैरेक्ट् एविडेन्स् कोरोबरेशन् न आवश्यकं, परन्तु अनुमानं तु कोरोबरेशन् आवश्यकमेव. तदर्थम् उपमानमपि स्वीकरोति. तदेव फिङ्गर् प्रिण्ट् एक्स्पर्ट् विट्नेसस्, तत्र उपमानम् आगच्छति. तदपि कोरोबरेटिव् एविडेन्स् एव, स्वतन्त्रतया न तिष्ठति. केवलं फिङ्गर् प्रिण्ट् अस्ति इति कारणेन तस्य केस् नो चेत् अक्यूस्ड् कन्विक्टेड् न भवति एव. तत्र अनुमानस्य कोरोबरेटिव् एविडेन्स् इति द्वारा उपमानस्य स्वीकरणं करोति. अनन्तरं चतुर्थं तु शब्दः. शब्दः तु इदानीमेव अहं शशिमहोदयात् स्पष्टीकरणं स्वीकृतवती. किमिति? आप्तवाक्यमेव शब्दः. आप्तवाक्यं जुडिशियल् सेन्स् वयं वदामः प्रीसीडेन्स् इति. सुप्रीं कोर्ट् आर्डर्स्, जड्ज्मेण्ट्स् और लीगल एक्सपर्ट्स् कमेण्ट्स् यत् सर्वम् अस्ति चेत्, तत्र एतादृश स्पष्टीकरणम् अस्ति चेत् तत् अनुमानस्य कोरोबरेशन् कर्तुं स्वीक्रियते. तदपि एतत् द्वितीयस्य स्पष्टीकरणार्थमेव स्वीक्रियते, न तु स्वतन्त्रतया तिष्ठति. एतत् केवलं एकं किमर्थं न्यायं पठनीयं, कथम् इदानीन्तनकालस्य उपयोगार्थं प्रयोक्तव्यः करणीयः इति केवलं वक्तुमेव अहं तत् भवतां पुरतः स्थापितवती. अन्यत् अधिकं वक्तुम् अहं शक्ता नास्मि. निश्चयेन न्यायं सम्यक् पठित्वा शास्त्रविषयः अनवधानतया वदति चेत्, तदपि मम एतादृश महत् पुरुषेभ्यः समक्षं वदति चेत् ममापि महान् दुःखः भवति. अतः भवतां पुरतः अस्ति न्यायं पठित्वा किं करणीयं. केवलम् अस्माकं पठन वस्तुतः तदर्थमेव अहमपि किञ्चित् पृष्ठतः आगतवती. नन्दज्येष्ठः उक्तवान् किञ्चित् श्रद्धा कर्मक्षेत्रे अधिकं दत्तमस्ति मया. ज्ञानक्षेत्रे किञ्चित् पृष्ठतः आगतवती. पुनः अहमपि श्रमं करोमि. ज्ञानक्षेत्रे किञ्चित् श्रमं करणीयमिति मयापि. परन्तु भवतः
ईश्वर अनुग्रहेण एकः सप्ताहः एतदर्थम् एक तर्कसङ्ग्रहस्य सम्पूर्णज्ञानं नो चेत् तत्र किञ्चित् उद्घाटन किञ्चित् तस्य सम्बन्धं कर्तुमपि शक्तवन्तः खलु. तस्य उपयोगः कथं करणीयम्. केवलं तर्कं पठित्वा तिष्ठति चेत् लोकस्य लोकान् बोधयितुं कष्टं भवेत्. परन्तु तयोः सम्बन्धः आधुनिकशास्त्रेण सह कः सम्बन्धः इति अपि पठित्वा पठति चेत् कदापि संस्कृतं मृतभाषा नो चेत् कदापि संस्कृतं केवलं भाषणार्थं नो चेत् शास्त्रभाषा साहित्यभाषा इति न वदति. संस्कृतं सर्वजनानां सर्वकालानां सर्वकालेषु आवश्यकी भाषा इत्येव भवति. तत् अस्माकम् एव कार्यं कथं संस्कृतस्य प्रयोक्तः कर्तव्यः इति. तदर्थं सर्वेषां संस्कृतमातुः अनुग्रहः भवति इति मम भाति. अहमपि संस्कृतमातुः अनुग्रहेण अस्यां वेलायां भागम् एकं लघुभाषणम् इति वक्तुं न शक्नोमि, सम्भाषणं कर्तुं शक्तवती. मम अपि सन्तोषः. सर्वेषामपि अनुग्रहः पुनः पुनः भवतु इति, पुनः पुनः मेलनार्थमपि सन्दर्भः भवतु इति उक्त्वा विरमामि. धन्यवादः. धन्यवादः भगिनी. न्यायशास्त्रस्य आवश्यकता तथा अस्माकं समाजे तस्य उपयोगः कथम् इति सम्यक्तया उक्तवती. धन्यवादः. अग्रे शास्त्रार्थकथनं कथं भवितुमर्हति इति एकप्रदर्शनं भवति. वेदांशी भगिनी तदा शशिमहोदयम् आह्वयामि. अनादिनिधनं देवं जगत्कारणमीश्वरं प्रपद्ये सत्यसङ्कल्पं नित्यविज्ञानविग्रहम्. न्यायसूत्रे अनादिनिधनं देवं जगत्कारणमीश्वरं प्रपद्ये सत्यसङ्कल्पं नित्यविज्ञानविग्रहम्. यदीयतर्ककिरणैः आन्दरध्वान्तसन्ततिं सन्तस्तरन्ति भास्वन्तम् अक्षपादं नमामि तम्. ओम श्री गुरुभ्यो नमः. हरिः ओम्. नमस्ते भाई. गौतम महर्षिणा न्यायसूत्रे प्रमाणप्रमेय संशयादि 16 पदार्थानां निरूपणं कृत्वा तत्र प्रमाणानि प्रत्यक्षानुमान उपमान शब्दाः प्रमाणानि इति प्रमाणचतुष्टयं निरूपितं. तत्र प्रसिद्धसाधर्म्यात् साध्यसाधनम्
उपमानमिति उपमानप्रमाणस्य लक्षणं तत्र प्रसिद्ध नाम सम्यक् ज्ञातेन समानधर्मेण साध्यस्य साधनम् उपमानमिति। अस्तु, प्रसिद्धसाधर्म्यं सर्वत्र भवेदिति नास्ति खलु। कदाचित् किं भवति, एकदेशसाधर्म्यं भवति, कुत्रचित् अत्यन्तसाधर्म्यमपि भवति। अतः कथम् एतद् उपमानं प्रमाणमिति अङ्गीकुर्मः वयं? तत्रापि एकदशसाधर्म्ये तु उदाहरणं वदामः, ऋषभः अनन्तरं महिषः अपि अस्ति, तयोर्मध्ये एकदशसामान्यमस्ति, किन्तु अत्यन्तसाधर्म्यनिमित्तं गौरेव गवयः इति अस्ति। अत्र तदेव एतदिति अपि भवति। अतः एतत् कथम्, अतः यद् किं वदामः, उपमानं प्रमाणं न भवति खलु। सर्वत्र यत् किं भवति, प्रसिद्धसाधर्म्यं न भवेदिति कारणात् एतद् प्रमाणेन अङ्गीकर्तुं न शक्यते। भवता उक्तम् अत्यन्तसाधर्म्यात् उपमानं न सिद्ध्यति अथवा प्रायैकदेशसाधर्म्यात् उपमानं न सिद्ध्यति, परन्तु उपमानस्य लक्षणं प्रसिद्धसाधर्म्यात् इति स्वीक्रियते। प्रसिद्धसाधर्म्यात् साध्यसाधनम् इति उपमानम्। अतः प्रसिद्ध नाम सम्यक् ज्ञातसाधर्मेणैव उपमानसिद्धिः भवति इति। अस्तु, प्रत्यक्षेण अप्रत्यक्षसिद्धिः भवति। यथा धूमं दृष्ट्वा पर्वतः वह्निमहान् इति शक्यते, अनुमाने शक्यते, किन्तु सर्वत्र अप्रत्यक्षस्य एवं प्रतिकूलम्। अप्रत्यक्षस्य दर्शनेन प्रत्यक्षमपि साधयितुं शक्यते किल। यथा किं वदामः, गो अस्ति, गोः दर्शनेन अत्र कश्चन वन्यमृगः अस्ति, गवयः, तस्य दर्शनमपि भवति। प्रत्यक्षं वयं गां पश्यामः, तेन अप्रत्यक्षस्य वन्यमृगस्य अपि किं भवति, तद् शक्यते। अतः एतद् उपमानम् इति यद् भवद्भिः उक्तं तत्तु अनुमाने अन्तर्भवति। पुनः किमर्थम् उपमानम् इति? तर्हि अनुमानं नाम अनुमाने यथा प्रत्यक्षेण धूमेन अप्रत्यक्षवह्नेः ग्रहणं क्रियते, परन्तु अत्र गवयः पदार्थः प्रत्यक्षः एव भवति। तत्र न अप्रत्यक्षे गवये प्रमाणार्थम् उपमानसिद्धिः नाम अप्रत्यक्षगवयस्य प्रमाणार्थम् उपमानं न उपयुज्यते, परन्तु गवयः प्रत्यक्षः एव भवति, तस्मात् उपमानम् अनुमाने नान्तर्भवति, उपमानम् अन्यत् प्रमाणत्वेनैव अङ्गीक्रियते इति। अस्तु, तथा भवतु। ओम श्री गुरु। धन्यवादः वेदांशी भगिनी तथा माश्। अग्रे व्यक्तिगीतं भविष्यति, तन्निमित्तं गायत्री भगिनीम् आह्वयामि। मैत्रीं भजत अखिलहृजेत्रीं, मैत्रीं भजत अखिलहृजेत्रीम्, आत्मवदेव परानपि पश्यत, आत्मवदेव परानपि पश्यत, युद्धं त्यजत स्पर्धां त्यजत, त्यजत परेष्वाक्रममाक्रमणम्, मैत्रीं भजत अखिलहृजेत्रीं, मैत्रीं भजत अखिलहृजेत्रीम्, जननी पृथ्वी
कामदुःखास्ते जनको देवः सकलदयालु दाम्यदत्त दयत्वं जनता श्रेयो भूयात् सकलजनानां श्रेयो भूयात् सकलजनानां श्रेयो भूयात् सकलजनानां श्रेयो भूयात् सकलजनानां सकलजनानाम् धन्यवादः गायति भगिनी। अत्र अस्माकं मध्ये न्यायसूत्रकार्यशालायाः मुख्य आचार्यः श्री हरिब्रह्मेन्द्रानन्दतीर्थस्वामिनः उपविष्टाः सन्ति। अस्मानुद्दिश्य किञ्चित् अनुग्रहभाषणं कुर्वन्तु इति प्रार्थयामि। श्रीगुरुभ्यो नमः। हरिः ओम्। अनादिनिधनं देवं जगत्कारणमीश्वरम् प्रपद्ये सत्यसङ्कल्पम् नित्यविज्ञानविग्रहम् श्रुतिस्मृतिपुराणानामालयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। ओम नमो नारायणाय। अत्र अधिष्ठान देवता रूपेण विराजमानं श्री सुब्रह्मण्य स्वामिनं मनसा प्रणम्य अत्र अस्मिन् कार्यक्रमे उपस्थितः गुरुवायूर परिसरस्य निदेशक महोदयः एवं मुख्य भाषणं कृतवती श्रीमती अन्ये च सर्वे उपस्थिताः श्रोतारः छात्राः वरिष्ठाः। अत्र अत्यंत सन्तोषस्य विषयः इयं न्यायशास्त्रस्य कार्यशाला षष्ठी कार्यशाला क्रमेण षष्ठी भवति इति। तत्र दर्शनशास्त्राणाम् अध्ययनं वस्तुतः सर्वत्र कलाशालासु प्रचलति इति अस्ति, किन्तु यादृशरूपेण यथा आवश्यकं तथा न प्रचलति इति तदा सर्वेषाम् अस्माकं स्पष्टमेव। कुतः इत्युक्ते दर्शनशास्त्रस्य अस्माकं जीवने किं प्रयोजनं, शास्त्राणां विषये वदामः तथैव
सनातनधर्ममधिकृत्यापि वदामः, किन्तु वस्तुतः सनातनधर्मस्य धर्माचाराणाम् आश्रयः कः इत्युक्ते शास्त्राणि एव आश्रयः। सनातनधर्मे शास्त्राणाम् अध्ययनं केवलम् अध्ययनार्थं न अभूत्, तेषाम् अध्ययनं जीवन आचरणार्थं। शास्त्राणां परिशीलन अनन्तरं शास्त्राणि परिशील्य तेषां जीवने कथं प्रयोजनमस्ति इत्येव आचरणरूपेण आसीत्। अत एव अद्यत्वे यथा शृणुमः तत्र तत्र जीवनकार्यम् अन्यदस्ति, अध्ययनकार्यम् अन्यदस्ति। अध्ययनं केवलं जीवनयापनार्थं धनादि सम्पादनार्थं भवति, किन्तु जीवनं तु तथा पृथगेव वर्तते इति। जीवने तादृशं तत्त्वज्ञानं न आवश्यकम्। जीवनयापनार्थं यद् आवश्यकं तदेव आवश्यकमिति अस्ति। अतः प्रोफेशनल लाइफ, पर्सनल लाइफ इत्यादि भेदेन आध्यात्मिक शास्त्रं, स्पिरिचुअल नॉलेज एवं साइंटिफिक नॉलेज, विज्ञानादि शास्त्राणि अन्यानि भवन्ति, आध्यात्मिक शास्त्राणि अन्यानि भवन्ति इत्यादि भेदकृतः। तत् सर्वं तथा न आसीत् अस्माकं दर्शने इति ज्ञातव्यम् अस्माभिः। कुतः इत्युक्ते यदैव वयं साइंटिफिक नॉलेज इति निश्चित्य अथवा आध्यात्मिक ज्ञानं, स्पिरिचुअल नॉलेज इति निश्चित्य जीवनात् पृथक् कुर्मः, इदानीं जीवनं तद् नास्ति, तद् ज्ञातव्यः विषयः, न कर्तव्यः विषयः, न आचरणीयः विषयः इत्यदा भवति। तदा तु अध्ययनस्य तात्पर्येण प्रयोजनमपि न सिद्ध्यति, तात्पर्येण अध्ययनमपि न भवति। अयं दोषः प्रायशः शतशः वर्षेभ्यः पूर्वमेव अस्माकं दर्शनशास्त्र अध्ययनेषु आगतः, इदानीं प्रतिष्ठितः दृश्यते। सर्वेपि एवमेव वदन्ति। तदनुभूय अत्यन्तं दुःखम् अनुभवामः। संस्कृत अध्ययन जगत्यपि एवमेव, अन्यत्र तु भवत्येव, किन्तु संस्कृत अध्ययन जगत्यपि विश्वविद्यालयेषु, अन्यत्र कलाशालासु सर्वत्र एवमेव प्रचलति। अतः ग्रन्थात् इदानीं न्यायशास्त्रस्य अध्ययनं कर्तव्यं चेत्, एकेन विद्यार्थिना न्यायशास्त्रस्य अध्ययनं कर्तव्यं चेत् तेन किं कर्तव्यम्? प्रथमतः मूलग्रन्थानां सम्यक् अध्ययनं कर्तव्यं, परिचयः आवश्यकः, कण्ठस्थीकरणमपि आवश्यकं भवति। न्यायवैशेषिकदर्शनयोः मूलग्रन्थः अस्ति तर्कसङ्ग्रहः। तर्कसङ्ग्रहस्य अध्ययनं प्रथमं भवति। तद् यदि मूलग्रन्थस्य कण्ठस्थीकरणं भवति चेत् सम्यक् एव तत्र अग्रे प्रयोजनाय भवति। अनन्तरं पदकृत्य व्याख्यानेन टीकया, पदकृत्य टीकया, तदपरं दीपिकया, तदपरं न्यायबोधिन्यादि सहितं
तर्कसङ्ग्रहस्य अध्ययनं भवति। एवं चेत् तर्कसङ्ग्रह मूलग्रन्थस्य अध्ययनं यदि तादृशेन प्रकारेण सम्पन्नं भवति, अग्रे आकरग्रन्थानां ज्ञानं तस्य स्पष्टं जायते, ततः प्रयोगः कथं भवति इत्यपि स जानाति। किन्तु अद्यत्वे तु तथा विषयाणाम् अवगाहनं कर्तुम् इच्छा नास्ति इत्युक्ते यदि छात्राः इच्छन्त्यपि तादृशी व्यवस्था नास्ति इति सर्वत्र शृणुमः। तदेव अत्यन्तं दुःखाय भवति। शास्त्राध्ययन नाम्ना कार्यं प्रचलति, किन्तु शास्त्राध्ययनं किमस्ति इति तत्र सूत्राणां परिचयः एव नास्ति, ग्रन्थानां परिचयः एव नास्ति। ये शोधकार्यं कुर्वन्ति तेपि कथञ्चित् शोधकार्यं कुर्वन्ति। शोधकार्यं वस्तुतः यथा कर्तव्यं तथा तु न भवत्येव, तत्र अवकाशः एव न लभ्यते। पूर्वतन ये विषयाः शोधिताः तत्र शोधकार्यं बहु अभवत्, तेषु एव विषयेषु नामान्तरेण प्रकारान्तरेण शोधकार्यं भवति इति एव सर्वत्र दृश्यते। अतः अत्र आवश्यकता का इत्युक्ते, मम एतद् वचनस्य तात्पर्यं दर्शनशास्त्राणां जीवने किं प्रयोजनम्, अस्माकं नित्यकार्येषु अथवा अन्यासु प्रवृत्तिषु, जीवनयापन उपायेषु, व्यवहारे, समाजे, आध्यात्मिकज्ञाने, तत्र दर्शनशास्त्राणां कः उपयोगः इति स्पष्टतया यदि अवधारणं भवति चेत् ततः अवश्यमेव गृह्णीमः। तदेव नास्ति, उपयोगस्य एव ज्ञानं नास्ति। तत्तु कस्मात् भवति इत्युक्ते विद्यालयेभ्यः एव भवति, आचार्येभ्यः एव भवति इति वक्तव्यम्। अतः सामान्यजनाः न जानन्ति, पितरौ अपि न जानतः, अतः कस्मात् भवति, अयं मुख्यः विषयः। यदि वयं सनातनधर्म प्रतिष्ठायै, सनातनधर्मस्य प्रचाराय किमपि कर्तुम् इच्छन्तः स्म, तर्हि अस्माकं प्रथमं कर्तव्यं भवति सनातनधर्ममूलशास्त्राणां ज्ञानं, विधिवत् ज्ञानम् आवश्यकम्। तद्विना यत्किञ्चित् कुर्मः तस्य प्रतिष्ठा न भवति, सम्यक् रूपेण शास्त्रीयतया प्रतिष्ठा न भवति। यदि जनाः पृच्छन्ति कति देवताः सन्ति, भवन्तः सनातनधर्मे कति देवताः सन्ति इति पृष्टे किम् उत्तरं? तद् देवताः बह्व्यः देवताः सन्ति, देवाः, देव्यः, कुलदेव्यः, अधिष्ठानदेवताः आदि आदि देवताः सन्ति इत्युक्ते देवताः तत्र प्रथमं तु देवानां संख्याविषये अस्माकं संशयः, सर्वेषां संशयः वर्तते चेत् कति देवताः सन्ति इत्युक्ते तत्र उत्तरं नास्ति। तत्र तत्र देवताः दृश्यन्ते, नामानि अपि न जानीमः। तदा ते किं वदन्ति? असंख्यदेवताः सन्ति भवतां दर्शने, सनातनधर्मे अनिश्चितदेवताः सन्ति, कथं तत्र देवता प्रार्थना भवेत्, शरणागतिर्भवेत्, कथं फलं वा प्राप्नुयात्। स एकः विषयः अन्येषां कृते। अस्माकं कः संशयः इत्युक्ते उपास्या देवता का इति। शिवः उपास्यो वा, विष्णुरुपास्यो वा, देवी उपास्या वा, उपास्या देवता का इत्युक्ते तत्रापि संशयः जायते। यदा
नवरात्री आगच्छति, तत्र देवी उपास्या भवति। अनन्तरं कृष्णजयन्त्यां कृष्णः उपास्यः, शिवरात्रि इदानीं निकटे भवति, शिवरात्र्यां शिवः उपास्यः इति इत्यादि अस्ति। अतः यदि युवानः पृच्छन्ति कः वस्तुतः उपास्यः, तदेव ज्ञातव्यमिति, तत्र निर्णयः कर्तुं शक्यते वा? येन निर्णयः न भवति। यदा कुतः इत्युक्ते तत्रापि फलं पश्यामः, तत्रापि फलं पश्यामः, तत्रापि फलं पश्यामः, सर्वत्र फलं पश्यामः। अतः तद् त्यक्त्वा यदि सरस्वतीमेव उपासते जनाः, तदा लक्ष्म्याः किं भवेत्? लक्ष्मी आवश्यकं खलु, एतत् सर्वं भवन निर्माणार्थं लक्ष्मी आवश्यकी। लक्ष्मीं विना सरस्वत्याः कथं प्रयोगः? अतः बुभुक्षितैर्व्याकरणं न भुञ्जते इत्यादि एकः श्लोकः अस्ति माघस्य इति। तत्र यद् आवश्यकं तद् आवश्यकमेव। अतः पुनः संशयः, लक्ष्मी उपास्या वा, सरस्वती उपास्या वा, पार्वती उपास्या वा, दुर्गा उपास्या वा इति संशयः। अतः संशय निवारणार्थं किं कर्तव्यम् इत्युक्ते शास्त्राणां तद् संबंधि शास्त्राणाम् अध्ययनं कर्तव्यम्। देवताः कति देवताः भवन्ति, देवतानां संख्या विषये किं प्रमाणम्, एकः देवः चेत् स कः, द्वौ चेत् कौ तौ, त्रयः देवाः भवन्ति चेत् के ते इति क्रमशः ज्ञातव्यम्। शास्त्रेषु सम्यक् व्यवस्थितमस्ति एतत् सर्वं, तत्र संशयः एव नास्ति, किन्तु तद् ज्ञानार्थम् अस्माकं प्रयत्नः न दृश्यते। तत्तु एकः विषयः। इदानीं साङ्ख्यशास्त्रं ज्ञात्वा, अद्यत्वे जनाः पृच्छन्ति साङ्ख्यशास्त्रमिति महत् प्रख्यापितं प्रसिद्धं शास्त्रमस्ति, तस्य ज्ञानेन अस्माकं जीवने किं प्रयोजनं भवति? साङ्ख्यशास्त्रं ज्ञात्वा जीवने किं प्रयोजनम्? इदानीम् आधुनिकशास्त्रेण तुलना सा भवति, तदपि केवलं शोधकार्यार्थं भवति। इदानीम् आधुनिकशास्त्रेण तुलनां कृत्वा किं प्रयोजनं प्राप्स्यामः? वस्तुतः किमपि प्रयोजनमस्ति वा? आधुनिकशास्त्रे किमपि उक्तं तद् तस्य सादृश्यं स्वरूपताम् अत्र दर्शयामः, अत्रापि तदेव अस्ति इति प्रयोजनम्, अन्ततः प्रयोजनं किं भवति? तत्रापि अस्तु, अत्रापि अस्ति, अस्तु, द्वयोः स्थानयोरस्तु, न वा अस्तु, प्रयोजनम् अस्माकं किमपि न सिद्ध्यति। अतः तस्य उत्कृष्टता ज्ञापनार्थं वा, अस्माकं शास्त्रस्य उत्कृष्टता प्रख्यापनार्थं वा एवं कुर्मः। अस्माकं मनसि तदेव भवति। इदानीम् आधुनिकशास्त्रेण तुलनां कृत्वा यदि आधुनिकशास्त्रे उक्ताः विषयाः तादृशाः विषयाः अस्माकं दर्शनशास्त्रेषु अपि अस्ति चेत् तेन आधुनिकशास्त्रस्य प्रामाण्यं तु सिद्धमेव, सर्वैरङ्गीक्रियते, सर्वलोकैरङ्गीक्रियते। अतः तेन सादृश्यम् अस्माकं शास्त्रेषु भवति चेत् अस्माकं शास्त्राणि अपि प्रमाणानि भवेयुः इति केषाञ्चित् कल्पना अस्माकं मनसि अस्ति। अतः तुलनां कर्तुं, तुलनात्मकशोधनकार्यादिकं कर्तुं प्रयत्नं कुर्मः। वस्तुतः तथा नास्ति। अस्माकं शास्त्राणां यत् प्रामाण्यं तद् आधुनिकशास्त्रस्य उत्पत्तेः सहस्रशः वर्षेभ्यः पूर्वमेव सिद्धमस्ति। तद् जीवने आचरणे अनुभूतमस्ति प्रामाण्यं। तद् पुनः कर्तव्यमिति न। प्रामाण्यस्य पुनः प्रामाण्यकरणे कः दोषः इति एते नैयायिकाः वदन्ति। एकं प्रामाण्यं पूर्वं सिद्धं, तस्य यदि पुनः प्रामाण्यमिच्छन्ति तस्य को अर्थः? सिद्धसाधनता इति दोषः। स्मरणं स्मरणम् इत्यपि सर्वं शब्दप्रयोगः। वस्तुतः किमिच्छन्ति तत् तेन सादृश्यं कृत्वा अत्रापि यदा अन्यत्र अस्ति तदेव अस्ति इति ख्यापनार्थमेव भवति। स्मरणं तु अन्यथा कर्तव्यम्। इदानीं तर्कसङ्ग्रहम् अधीत्य
सूत्राणाम् अन्येषां सर्वेषां स्मरणं कर्तव्यं भवति, तद् अध्ययनार्थं भवति। किन्तु तुलना तद् वदामि अग्रे, एतादृशं प्रचोदनं। किन्तु दोषः कः इत्युक्ते अन्येन शास्त्रेण यस्य प्रामाण्यं पूर्वमेव सिद्धं तद् सिद्धमेव भवति, प्रामाण्यसिद्धौ भवतः ज्ञानं नास्ति इति न शास्त्रस्य दोषः न आचार्याणां दोषः। इदानीम् आयुर्वेदशास्त्रे अत्र यथा न्यायशास्त्रेपि न्यायभाष्यकारैरपि उदाहरणत्वेन स्वीकृतम्, आयुर्वेदशास्त्रे रोगनिवारणार्थम् उपायाः निश्चिताः सन्ति। तद् शतशः सहस्रशः वर्षेभ्यः अनुभूतविषयाः यदा निश्चिताः सन्ति रोगनिवारणात्। किन्तु इदानीं किं पश्यामः, आयुर्वेदशास्त्रस्य प्रामाण्यार्थम् इदानीम् अत्र कोरोना काले एतत् सर्वं बहिरागतम्। आयुर्वेदशास्त्रे एतदस्ति, ओहो एतदस्ति चेत् अत्र प्रामाण्यमस्ति, कोरोना निवारणार्थम् इम्यून् सिस्टम् डेवलप् तद्वृद्ध्यर्थम् एतत् सर्वं कर्तव्यमिति। तस्य केवलं तत्र हास्यास्पदमेव भवति। यतः अस्माकं ऋग्वेदस्य उपवेदरूपेण प्राक्कालादारभ्य, अनादिकालादिति वक्तव्यं किन्तु प्राक्कालादिति अस्तु, प्राक्कालात् आरभ्य आयुर्वेद औषधीनां प्रयोगः सिद्धः एव। एते न जानन्ति, एते वैद्याः इदानीं न जानन्ति, तेषां प्रयोगः न जानन्ति। कुतः? तेषाम् अध्ययनमेव न अभवत्। तद् कस्य दोषः? आयुर्वेदशास्त्रस्य दोषो वा? कस्यापि न। अतः यस्य प्रामाण्यं पूर्वं निश्चितं तत्र पुनः प्रामाण्यकरणाय प्रयासः न कर्तव्यः। अयमेकः दोषः। अन्यः दोषः कः इत्युक्ते, ये अस्माकं महर्षयः आसन्, महान्तः ऋषयः ये आसन्, अनुभूतज्ञानाः ये आसन्, तेषां ज्ञानेनैव एतत् शास्त्राणां प्रणयनं चक्रुः। ये एवं शास्त्राणां प्रणयनं चक्रुः तेषां प्रामाण्यं ज्ञानेनैव सिद्धं, तपसा ज्ञानेन सिद्धमस्ति। इदानीं तानि शास्त्राणि स्वीकृत्य किं वदामः, तत्र प्रामाण्यम् अन्वेषणीयम्, एतत् तदा भवति वा न वा इति पुनः अन्येन शास्त्रेण, यद् किमपि अस्तु, आधुनिकशास्त्रं वा किमपि अस्तु, अन्येन शास्त्रेण तस्य प्रामाण्यकरणे तेषामपि अपमानरूपेण भवति, निन्दारूपेण भवति, तेषां प्रामाण्यमेव न सिद्ध्यति इति। ये चरकाचार्याः अन्ये आचार्याः आसन् आयुर्वेदादिशास्त्रेषु, ते तु बहुकालं तपकृत्वा तपःपूतमनाः तेषां ज्ञानम् एवम् अभवत्। तद् ज्ञाने तु संशयः नास्ति, किन्तु वस्तुतः तत्सर्वं न उपलभ्यते इति न तेषां दोषः, न शास्त्रस्य दोषः, दोषस्तु अस्माकमेव। अतः शास्त्राणां तुलनात्मक अध्ययनं मया उच्यते, अस्माकं मनसि एवं स्पष्टता भवेत्। अस्माकं शास्त्राणां तोलनेन प्रामाण्यकरणाय प्रवृत्तिर्मास्तु, तथा तद् आवश्यकं न, तत् कदापि कर्तुं न शक्यते। इदानीं पतञ्जलयोगसूत्र मनशास्त्र इति अस्माकं शास्त्रेषु मनशास्त्रग्रन्थत्वेन प्रसिद्धमस्ति योगसूत्राणि। किन्तु योगसूत्रेषु यादृशं मनशास्त्रमस्ति, यावद्विपुलमस्ति, सूक्ष्मतया अस्ति, गम्भीरेण अस्ति, तावदद्यापि मनशास्त्रे तत्र 10 भागस्यापि प्रवृत्तिर्न अभवत्, इतोपि अधिकं कर्तव्यमस्ति। अतः तेन अस्य तुलनं कथं भवति? कदाचित् एवं वक्तुं शक्नुमः, पितुः तुलना पुत्रेण भवति, पुत्रस्य तुलना पित्रा अपि भवति इति कदाचित् भवति। किन्तु वस्तुतः पितुः तुलना कदापि पुत्रेण न क्रियते। पुत्रः बुद्धिमान् इत्यतः पिता अपि बुद्धिमान् स्यात् इति भवति वा? तद् सम्यक् न भवति। पितुः प्रामाण्यं
पूर्वमेव पितुः सकाशादेव पुत्रस्य जन्म इत्यतः पुत्रस्य यद् वैशिष्ट्यं यः गुणः स पितुः सकाशादेव, अतः पितुः श्रेष्ठता एव पुत्रस्य श्रेष्ठस्य कारणं भवति इति सामान्यव्यवहारे एवं चिन्तयामः। एवं चेत् तोलनं किमर्थं क्रियते इति कंपेरेटिव् स्टडी इति भवति, सर्वत्र एवमेव दृश्यते। तोलनं किमर्थं क्रियते इत्युक्ते शास्त्र विषयाणां ज्ञानं नास्ति येषाम् अस्माकं शास्त्रविषयाणां न्यायादिशास्त्रविषयाणां साङ्ख्यदर्शनादीनां येषां ज्ञानं नास्ति। तत्र किमुक्तं तेषु शास्त्रेषु किमस्ति इति केवलं ज्ञापनाय ये अधीत आधुनिकशास्त्राः सन्ति तेषां कृते तेषां पारिभाषिकशब्दानां प्रयोगेन यः आट्टम् इति अस्ति तदत्र परमाणुरिति ख्याप्यते इत्यादि तेषां पारिभाषिकशब्दानां प्रयोगेण, यतः तानेव शब्दान् ते जानन्ति, एतेषां शास्त्रीयशब्दानां शास्त्रीयपारिभाषिकशब्दानां तेषां ज्ञानं नास्ति। तस्यां स्थितौ केवलं यथा शब्दप्रयोगः तत्र अस्ति तदा अत्रापि अस्ति। शब्दसामान्येन तत्र केवलं ख्यापनाय भवति इति कोशग्रन्थाः इव एव कार्यं भवति। किन्तु प्रामाण्यज्ञापनं यत्र अन्य एकः विषयः तत्र विशेषरूपेण ज्ञातव्यः, अस्माकं शास्त्रेषु प्रामाण्यनिश्चयाय ये नियमाः स्वीकृताः अङ्गीकृताः नियमाः, यथा इदानीं न्यायशास्त्रे वयं पश्यामः केन उपायेन प्रामाण्यनिश्चयं भवति इति। ये उपायाः यानि प्रमाणानि स्वीकृतानि तानि तथैव आधुनिकशास्त्रे न स्वीक्रियन्ते। तेषां प्रमाणानि अस्माकं नास्ति, अस्माकं प्रमाणानि तेषामपि नास्ति। अतः प्रामाण्यभेदादपि प्रामाण्यप्रमाणशास्त्राणां भेदादपि तेन सादृश्यमस्य न भवति। कथं कर्तुं शक्यते? इदानीम् आधुनिकवैद्यशास्त्रस्य अलोपति इति नाम, अलोपतिशास्त्रस्य यादृशी प्रवृत्तिः येन क्रमेण प्रवृत्तिः तथा आयुर्वेदस्य नास्ति। रोगः स एव, किन्तु उपायनिर्णयः निदानं तु भिन्नतया भवति, एक्सामिनेशन् भिन्नतया भवति, एकरूपेण न भवति। अतः तत्र यः निर्णयः स एव अत्रापि निर्णयः इति प्रमाणशास्त्रदृष्ट्या तदा कर्तुं न शक्यते इत्यपि दोषः। अतः यत्र यत्र तुलनां कुर्मः तत्र जीवने इदानीम् अस्माकं जीवने तस्य किं प्रयोजनमिति दृष्ट्या यदि तुलनां कुर्मः चेत् तद् समीचीनं भवति। एतद् ज्ञात्वा अस्माकं जीवने किं प्रयोजनं भवति इति, यथा साङ्ख्ययोगशास्त्रं ज्ञात्वा अस्माकं जीवने बहु प्रयोजनं भवति। इत्युक्ते मनः कथं कार्यं करोति, शरीरं कथं कार्यं करोति, शरीरस्य संयमः कथं कर्तव्यः, मनस्संयमः कथं भवति, विषयाणाम् इन्द्रियाणां सम्पर्के जाते ततः यद् ज्ञानम् उत्पद्यते तत् कथम् उत्पद्यते, ज्ञानानन्तरं स्मृतिः, संस्कारः, वासनाः एतत् सर्वं कथं भवन्ति, अनन्तरं वासना अनुसारेण पुनः अस्माकं जीवनं कथं भवति, एतत् सर्वं शास्त्रात् ज्ञात्वा यदि तद् विषये परिशीलनं कृत्वा अभ्यासं कुर्मः तद् साक्षात् प्रयोजनाय भवति। एतत् सर्वं ये कुर्वन्ति तेषां मध्ये तत् स्पष्टं दृश्यते, तद् कर्तुं शक्यते। अतः तदनुसारेण शास्त्राणां तोलनं कर्तुं शक्यते। एतत् दृष्ट्या तद् समीचीनमस्ति इति कर्तुं शक्यते। किन्तु मम प्रथमः आशयः यः आसीत् प्रामाण्यनिश्चयाः ये प्रवृत्ताः, प्रामाण्यनिश्चयार्थं ये प्रवृत्ताः तेषां कृतेपि किञ्चित् वक्तव्यं भवति अस्माकं। ते तु वदन्ति भवतः शास्त्रप्रामाण्यं नास्ति, तत् सर्वं कल्पितमेव वर्तते,
किमित्युक्ते परीक्षा न कृता कल्पितं वर्तते इदानीं पश्यन्तु न्यायशास्त्रे एकैकस्य शब्दस्य परीक्षा क्रियते एवमेव मीमांसाशास्त्रेपि एवमेव वेदान्तशास्त्रेपि सर्वत्र परीक्षा व्यवस्था वर्तते परीक्षा इत्युक्ते यत् किञ्चिदुच्यते सिद्धान्तिना वा पूर्वपक्षिणा वा तस्य प्रमाणेन प्रमाणीकृत्य एव वक्तव्यं प्रमाणं विना किमपि न वक्तव्यम् इति नियमः अस्ति तदपि बुद्ध्या सूक्ष्मतया निश्चीयते तत्र कल्पना कापि नास्ति दर्शनशास्त्रेषु विशेषतः ततः तद् अप्रामाण्यमिति वक्तुं न शक्यते तदस्तु किन्तु ये अप्रामाण्यं वदन्ति अत्र प्रामाण्यं नास्ति इति वदन्ति तेषां कृते तेषां इत्युक्ते तद् ख्यापनाय यदि अत्र आवश्यकः चेत् उदाहरणानि स्वीकृत्य वक्तुं शक्यते अस्तु अत्र एवमस्ति अतः ततः पूर्वमेव तद् ज्ञापितम् इत्यादिकं बोधयितुं शक्यते तावदेव ततः नास्तिकान् प्रति एव यदि ये आस्तिकाः सन्ति तेषां तद् न आवश्यकं किन्तु अद्यत्वे दोषः कः इत्युक्ते ये आस्तिकाः ते एव वस्तुतः प्रामाण्यं न स्वीकुर्वन्ति केवलम् आस्तिकाः सेश्वरवादिनः ईश्वरः कः इति ते न जानन्ति ईश्वरस्य स्वरूपं कथं ज्ञातव्यम् इत्यपि न जानन्ति किन्तु सेश्वरवादिनः तेपि अर्धनास्तिकाः एव भवन्ति अतः केनापि यदि प्रश्नः आगच्छति चेत् त्वरितमेव तस्य निराकरणं भवति तद् कदाचित् त्यज्यते च एतत् सर्वं कल्पितमस्ति ईश्वरः इति नास्ति शास्त्राणां प्रामाण्यमपि नास्ति अस्माकं जीवने यद्यत् क्रियते तत्सर्वं केवलं सामान्यव्यवहाराय एव कल्पितव्यवहाराय एव क्रियते इत्यादि उक्त्वा सर्वं ते त्यजन्ति इति स्थितिः अतः प्रथमदृष्ट्या अस्माभिः शास्त्राणां परिचयः कर्तव्यः यदि वयं कुत्रापि अध्ययने वा सामान्यव्यवहारे वा शास्त्राणां यद् अस्माभिः शक्यं तथैव शास्त्राणाम् अभ्यासः कर्तव्यः अत्र दर्शनशास्त्राणां विशेषतः प्रथमतः अभ्यासः भवति चेत् दर्शनशास्त्रेषु सर्वं यद् सिद्धान्तितं तत्सर्वं युक्त्या प्रमाणेन भवति तत्तद् शास्त्रप्रक्रिया दृष्ट्या सम्यक् संस्थापितमेव भवति प्रतिष्ठापितं भवति अतः दर्शनशास्त्रस्य अध्ययनम् अस्मै उपकाराय भवति इत्यत्र कोऽपि सन्देहः न अतः सर्वे अस्य पुनः पुनः अध्ययनं कुर्वन्तु अहं तु एतद् दृष्ट्वा तद् सन्तुष्टः इति भवन्तः अध्ययनार्थम् आगताः सप्ताहपर्यन्तं किञ्चित् अध्ययनं कृतवन्तः पूर्णतया परिचयः अपि न अभवत् इति मे मतिः किन्तु सामान्येन न्यायशास्त्रस्य स्वरूपं किम् इति सामान्येन ज्ञातवन्तः अतः अध्यायद्वयस्यैव अध्ययनं अत्र इदानीं अस्माभिः कृतम् इतः परम् आगामी कार्यशालायां यदा भवति तदा तृतीय अध्यायादारभ्य पञ्चम अध्यायपर्यन्तम् अध्ययनं करिष्यामः भवन्तः यदि अवकाशः लभ्यते चेत् पुनरागच्छन्तु यतः तत्र प्रमेयादीनां परीक्षा निर्णयः इत्यादिकं भवति एवं यावच्छक्यं वयं तथा अभ्यासं कुर्मः इतः गत्वा अपि एतादृशशास्त्राणां परिचयः पुनः पुनः कर्तव्यः यदा यदा समयः लभ्यते अवसरः लभ्यते तदैव अभ्यासः अग्रे भवतु तेन सनातनधर्मस्य अधिकाधिकं परिचयः गहनतया परिचयः अभिभवति तद् समाजे सर्वेभ्यः उपयोगाय भवति इति उक्त्वा गुरुचरणयोः सप्रणतिपूर्वकं नमस्कारं कृत्वा अनन्तरं अग्रेपि एवमेव अस्माकं कार्यक्रमः
उत्तरोत्तरं वृद्ध्या भवेत् इति आशीः एवं भवतु इति ततः विरमामि। हरिः ओम्। नारायण। श्रीगुरुभ्यो धन्यवादाः। अग्रे अस्माकं कार्यशालायाः मुख्य आचार्यस्य कृते फलदानेन सम्माननं कुर्वन्तु इति ज्येष्ठान् प्रार्थयामि। धन्यवादाः। अग्रे शैन् महोदयाय पुस्तकप्रदानेन सम्माननं कुर्वन्तु इति नन्दकुमार महोदयं प्रार्थये। धन्यवादाः। अग्रे अस्माकम् अतिथिः श्री श्रीकला भगिन्याः कृते पुस्तकप्रदानेन सम्माननं कुर्वन्तु इति प्रार्थये। धन्यवादाः। धन्यवादसमर्पणार्थम् अस्माकं संयोजकः श्री श्रीधरनाचार्यं प्रार्थये। विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणनबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये। अत्र न्यायसूत्रकार्यशालायां केन्द्रीयसंस्कृतविश्वविद्यालयस्य एवं शारदागुरुकुलस्य सहयोगेन तत्र ICPR इत्यस्य आर्थिकसहयोगेन सञ्चाल्यमानायाम् अस्यां तत्र अन्तिमसमापनसमारोहे स्मः। तत्र आदौ सर्वादौ तत्र धन्यवादकुसुमाञ्जलिः समर्प्यन्ते आचार्येभ्यः। तत्र प्रथमं किमस्ति इति चेत् इदानीम् अनुगृहीतं 10 दिनानि तत् इति अनेन सह स्वामिनाम् अनुग्रहभाषणेन इदमपि अवगतम् अग्रेपि वयम् एतस्य सूत्रस्य ग्रन्थसमाप्ति कृत्वा अग्रिमकार्यशालायाम् आचार्याः अवशिष्टभागः अपि तत्र आचार्याणाम् अनुग्रहेण वयं ज्ञानं प्राप्नुमः इति अत्यन्त आनन्दः। तर्हि तत्रापि प्रतिविषयं यथा वयं जानीमः अत्र सर्वेपि न पण्डिताः ये श्रोतारः ते सर्वेषामपि तत्र
शास्त्रस्य पूर्वज्ञानम् आसीत् इति वक्तुं न शक्यते, किन्तु तेषां स्तरं ज्ञात्वा तदनुसारं यथा वक्तव्यं, यथा मन्दगत्या सरल उदाहरणैः बोधनीयं, तथा आचार्येण तत्र अनुगृहीतमस्ति। वस्तुतः शास्त्रशिक्षणम् अतिवेगेन तत्र किं भवति, यथा न अवगम्यते तथा वेगेन गच्छति। अध्यापनमपि तथैव भवति। अत्र शिष्यवात्सल्यं तत्र प्रधानं कारणं, येन इदानीं तत्र अध्यायद्वयेन इयं कार्यशाला इदानीं तत्र तत्र कालस्य अनुगुणेन समाप्ता, किन्तु अग्रे आचार्यैः अनुग्रहं प्राप्नुमः। अतः धन्यवादकुसुमाञ्जलिमहम् आचार्याणां चरणपादकमले अहं समर्पयामि। एवं तत्र विशिष्टाः अतिथिरूपेण समागताः वर्तन्ते तत्र केरळ उच्चन्यायालयस्य अधिवक्त्री श्रीकला महाभागा। तत्र सर्वे भगिनी इति उक्त्वा अहमपि भगिनी इत्येव सम्बोधनं करोमि। तर्हि तथा सारल्येन अस्माकं कृते इदानीन्तनकाले तत्र किम् एविडेन्स् इत्यादिषु प्रमाणस्य सन्तुलनं कृत्वा महोदया बोधितवती। स्वयं न्यायशास्त्रं पठिष्यामि इत्यपि उक्तवती। एवं ये तत्र सन्ति तादृशाः सर्वेपि यदि न्यायशास्त्रं पठन्ति, बहिः समाजं गत्वा तत्र कोर्ट् मध्ये एवमस्ति तत्र इति उदाहरणार्थं न्यायशास्त्रस्य गौतमसूत्रस्य प्रमाणादिकं स्वीकृत्य वा वदन्ति, तर्हि सर्वेषु अपि शास्त्रस्य प्रचारः भवति इति ताभ्यः अपि अहं धन्यवादान् प्रार्थयामि, समर्पयामि। अपि च इदानीं अहम् अत्र 11 दिनानि अत्र स्थित्वा, न 11 दिनानि, ततः पूर्वमपि वारद्वयम् अत्र आगतवान् अस्मि। मम सम्पूर्णरूपेण भवान् गत्वा तत्र पूर्णं कृत्वा एव परिसरम् आगच्छतु। कार्यस्य सफलता उत्तमा भवेत्। कारणमिदं स्वामिनां कार्यम्, अपि च तत्र न्यायसूत्रस्य दर्शनसम्बन्धिता इयं कार्यशाला इति सर्वं मनसि मम कृते विशेषरूपेण तत्र अनुमतिं दत्तवन्तः। मम परिसरस्य, गुरुवायूर् परिसरस्य निदेशकाः प्रोफेसर् के शैन् महोदयाः सर्वत्रापि स्वातन्त्र्येण यत्किञ्चित् पृच्छामि तत्र अनुगृहीतवद्भ्यः तेभ्यः अपि कार्यक्रमपक्षतः हार्दान् धन्यवादान् व्याहरामि। एवं तत्र इतोपि वक्तव्यं चेत् कार्यक्रमस्य संयोजकः अस्मि, तथापि मुख्याः सन्ति कार्यक्रमस्य सम्पूर्णस्य अस्य समन्वयकाः तत्र नन्दकुमार महोदयाः। अति सरल सर्वमपि कार्यं तत्र कुर्वन्ति, किन्तु द्रष्टेन अहं भवत्सु एकः इति तादृशभावनया आचार्याः इमे सहयोगं कुर्वन्ति। अग्रेपि एवमेव विश्वविद्यालयेन एवं गुरुकुलेन सह च मिलित्वा कार्यशालाः, बह्व्यः कार्यशालाः भवन्तु। तत्र बहवः तेन सफलान्विताः भवन्तु इति तेभ्यः अपि नन्दकुमार महोदयेभ्यः तत्र हार्दान् धन्यवादान् व्याहरामि। एवं तत्र एकं वक्तव्यं, इण्डियन् कौन्सिल् आफ् फिलासॉफिकल रिसर्च तत्र यद् वर्तते तस्य आर्थिकसहयोगेन अयं कार्यक्रमः सञ्चालितः वर्तते। तत्र सच्चिदानन्द महोदयाः तेपि तत्र यथा पूर्वम् अनुमतिं दत्तवन्तः, अहं कुर्वन्तु, वयं कुर्मः इति। तत्र ICPR इति विषये सर्वे ज्ञातव्यम्। इदं तावत् तत्र आभारतं सर्वत्रापि तत्र फिलोसॉफी यत् दर्शनशास्त्रमस्ति, दर्शनस्य अनुसन्धानविषये एवं तत्र विभिन्नेषु तत्र प्रमोशन् इत्यपि वयं वदामः। अग्रे प्रचारप्रसारादि विषये विभिन्न आर्थिक साहाय्येन सह अन्यदपि करोति। इदमिदानीं लेखनस्पर्धा, वाचनस्पर्धादि स्पर्धादयः अपि सञ्चालिता वर्तते। तर्हि तस्य कृतेपि तत्पक्षतः अस्मत्पक्षतः धन्यवादान् व्याहरामः। अपि च अस्मत्सु एका शिक्षणनिदेशिका वन्दना भगिनी, अस्य गुरुकुलस्य शिक्षणनिदेशिका अस्ति। सर्वमपि कार्यं
स्वयं न केवलं शिक्षणनिदेशिका इति सामान्यं सरलं कार्यम् अपि सह कृत्वा अस्मान् नीतवती। अतः ताभ्यः अपि तत्र हार्दान् धन्यवादान् व्याहरामि। एवं तत्र प्रबन्धक विशिष्ट अध्यापकाः अपि रामकृष्ण भट्ट महोदयाः उद्घाटनसत्रे आहत्य एवं भवतां कृते प्रथमदिने कक्ष्यां स्वीकृतवन्तः। एवं डॉक्टर के.वी. वासुदेवन महोदयाः द्वितीयदिने तर्कसङ्ग्रहस्य वर्गान् स्वीकृतवन्तः। एवं तत्र विश्वविद्यालयस्यैव गुरुवायूर् परिसरस्य न्यायविभाग अध्यापकाः डॉक्टर O.R. विजयराघवन महोदयाः। एवं तिरुवनन्तपुरं तत्र E.M. देवन महोदयः तत्र न्यायविभागस्य अध्यापकः। एवं के.ई. गोपालदेशिकन् इति कालडि विश्वविद्यालये सन्ति। ते सर्वेपि तर्कसङ्ग्रहम् अत्र भवतां कृते यद् आवश्यकं न्यायसूत्रस्य अवगमनाय यस्य अवगमनम् अपेक्षितं तत् स्पष्टम् अध्यापितवन्तः। तेभ्यः सर्वेभ्यः अपि एकवाक्येन धन्यवादं व्याहरामि। इदं सर्वं प्रत्यक्षतः एतेषां फलं पश्यामः, परोक्षतः अपि ये पृष्ठतः स्थित्वा अन्येपि अत्र अस्माकं कृते सहयोगं कृतवन्तः। यथा वा दिव्या भगिनी कार्यालये तत्र बहु आरम्भात् आन्तम् इतोपि कार्यं न समाप्तम्, अग्रेपि तत्र कार्याणि भवन्ति, सर्वत्र स्थित्वा सहयोगं कृतवती। एवं विशेषरूपेण 10 दिनानि उत्तमं भोजनं कृतवन्तः, प्रातः अल्पाहारः, एवं तदनु पेयं, तदनु किं भोजनं, सायङ्काले पुनः तत्र स्नाक्स् वित् एकैकस्मिन् दिने भिन्न भिन्न रुचियुक्तं रात्रौ इति यथा समयं अत्र कार्यं सम्यक् चलति चेत् तत्र अधः भोजनसमये समये यथा सिद्धं भवेत् तर्हि तदर्थं सन्तोष महोदयः अत्यन्त प्रेम्णा मनसा सर्वेभ्यः तत्र भोजनं दत्तवान् अस्ति। तेभ्यः एवं तस्य धर्मपत्नी जिषा भगिनी एवं तस् मित्रं जैनन् महोदयः सर्वेभ्यः अपि धन्यवादाः। एवं तत्र गोशालायां स्वामिनः स्थातुं व्यवस्थां कल्पयित्वा तत्र गोदर्शनं गोसेवामपि कर्तुम् अस्माकं सर्वेषां कृते तत्र सहयोगं कृतवान् महोदयः आगतवान् अस्ति, जयन् महोदयः, तेभ्यः अपि धन्यवादाः। एवं कार्यान व्यवस्था इतर व्यवस्थादिकं हरिहरन् महोदयः कृतवान् अस्ति, तेभ्यः धन्यवादः। इदानीम् अत्र विद्यमानाः एव न अपि तु बहिः अपि ये सन्ति तेपि तत्र पश्येयुः इत्यत्र लैव् टेलिकास्ट कर्तुम् आन्तम् 11 दिनानि लैव् टेलिकास्ट कृते सहयोगं कृतवान् शेषु महोदयः, तेभ्यः अपि विशेष धन्यवादाः। एवं भागबाजः भवन्तः सर्वेपि अत्र ये छात्राः आरभ्य विशिष्टाः ज्येष्ठाः सर्वेपि न केवलं संस्कृत अध्येतारः, संस्कृत प्रेमिणः, तत्र कॉमर्स एवं इतर इंजीनियरिंग तत्र विभिन्नेषु विषयेषु अध्ययनं कृत्वा यः रामकृष्ण भट्टः विद्यालयस्य स्पर्शनमपि न्यूनमेव कृतवान् इति तादृशाः सर्वेपि अत्र संस्कृतं क्षेत्रम् आगत्य तत्र न्यायसूत्रस्य श्रवणं कृतवन्तः। भवद्भ्यः सर्वेभ्यः अपि धन्यवादाः, अभिनन्दनानि च। एवं तत्र अपि च अनिल शंकर महोदयः, लक्ष्मी भगिनी एते सर्वेपि सहयोगं कृतवन्तः, मध्ये मध्ये साहाय्यं कृतवन्तः, तेभ्यः सर्वेभ्यः धन्यवादः। अन्ते जिष्णु अस्ति, सः सम्यक् चालितवान्, सः केवलम् इदं कार्यं न श्रवणम् अपि तु अस्माकं कृतेपि विभिन्न साहाय्यं कृतवान्। अतः सर्वेभ्यः प्रत्यक्ष अप्रत्यक्ष भूतेन अत्र अस्य कार्यक्रमस्य समाप्तये तत्र सहयोगं कृतवद्भ्यः सर्वेभ्यः छायाचित्रग्राहकेभ्यः सर्वेभ्यः एकवाक्येन पुनः धन्यवादम् उक्त्वा विरमामि। स्वरात्। धन्यवादाः। अग्रे अस्माकं दक्षिणासमर्पणस्य अवसरः अस्ति। एवं दक्षिणां समर्प्य प्रसादमपि स्वीकृत्य अग्रे गच्छामः। एकैकः क्रमशः आगच्छन्तु। दक्षिणां समर्प्य
दक्षिणानन्तरं क्षम्यतां प्रसादं स्वीकृत्य अत्रैव तिष्ठामः गणशः छायाचित्रमपि स्वीकर्तव्यम् इति अस्ति।
शान्तिमन्त्रं वदामः। प्रथमपङ्क्तिं वदामि, अनन्तरं मिलित्वा वदामः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। शीघ्रं सर्वे आगच्छन्तु अत्र। अतः पानीयस्य व्यवस्था कृता अस्ति। सर्वे तत्र गच्छामः, पानीयस्वीकरणार्थं गच्छामः।